स्वागतम् अत्र भवतां सर्वेषां ईपीजी पाठशालायाम्। अहं डॉक्टर सुधांशुभूषण पंडा श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठस्य धर्मशास्त्र विभागे सहायकाचार्य पदेन कार्यरतोऽस्मि। अत्र अद्य अस्माकं पाठः भवति धार्मिक परंपरा ज्ञानं च। तत्र भारतीय धार्मिक परंपरा तत्र धर्मः, धर्मतत्त्वेषु पुनः स्मार्त धर्मश्च इति बिन्दुद्वयं गृहीत्वा अत्र पाठः प्रवर्तिष्यति। वस्तुतः भारतदेशोऽयं धर्मनिरपेक्षराष्ट्रमस्ति। अस्मिन् देशे बहुमतावलम्बिनः बहुकालात् स्वजीवननिर्वाहं कुर्वन्ति। अस्मिन् देशे सर्वेषामेव समानो अधिकारः वर्तते। न कस्यापि वैशिष्ट्यं न कस्यापि तत्र प्राधान्यम् अत्र अस्ति। अतः भारतदेशस्य वैशिष्ट्यं यद् उच्यते तत्तु विविधतायामेव विद्यते। अतः भगवता मनुना स्पष्टम् अत्र उद्गीरितं यत् एतद्देशप्रसूतस्य सकाशादग्रजनमनः स्वं स्वं चरित्रं शिक्षेरन् पृथिव्यां सर्वमानवाः। अपि च सर्वेषां लोकानां सर्वेषां गणानां सर्वेषां जनानाम् अत्र यतो हि प्राधान्यं वर्तते, यतो हि प्रामाण्यं वर्तते, ततः गौतम धर्मसूत्रकारेण गौतमेन उक्तं देश जाति कुल धर्माश्चाम्नायैः अविरुद्धाः प्रमाणानि इति। अतः भारतस्य वैशिष्ट्यं धर्मे वर्तते। धर्म एव भारतवर्षस्य देशस्यास्य महत्वं प्रधानभूतं च उपादानं भवति। धर्मस्य व्याख्या परिभाषा प्राचीनयुगादारभ्य अद्यावधि भारतीय संस्कृतिः धर्मम् आश्रित्य प्रचलति। धर्मस्य स्वरूपविषये देशकालानुरोधेन धर्मशास्त्रकारैः स्वस्वमतानि भिन्नरूपेण प्रकटितानि। उक्तं यथा धर्मः यो बाधते धर्मान् न स धर्मः कुधर्मस्तत् अविरोधी तु यो धर्मः स धर्मः सत्यविक्रमः। यो धर्मः सर्वेषां धर्माणाम् अविरोधी स्यात् सः प्रकृतधर्मो भवति। यो अन्येषां धर्माणां विरोधं करोति सः कुधर्मो भवति। ध्रुवि धारणपोषणयोरित्यस्मात् धातोः मन प्रत्यये कृते धर्मशब्दो निष्पद्यते। वस्तुतोऽयं धर्मशब्दः विश्वस्य धारकरूपेण लोकानां पालकरूपेण च स्वीक्रियते। पुनश्च अस्य व्युत्पत्तिः भागत्रयेण कल्पिता। यथा ध्रियते लोको अनेन इति धर्मः, धरति धारयति वा लोको अनेन इति धर्मः, ध्रियते लोको यात्रा निर्वाहार्थं यः स धर्म इति। धर्मस्य लक्षणं धर्मलक्षणम् इति षष्ठीसमासेन धर्मलक्षणपदं समस्यते। यद्यपि बहुष्वपि शास्त्रेषु धर्मस्य स्वरूपविमर्शे स्वातन्त्र्यं वर्तते, तथापि विपश्चितः सर्वे मनोः प्राथम्यं प्रामुख्यं च स्वीकुर्वन्ति। भगवता मनुना स्वस्मृतौ इत्थं प्रतिपादितं यत् विद्वद्भिः सेवितः सद्भिर्नित्यम् अद्वेषरागिभिः हृदये नाभ्यनुज्ञातो यो धर्मस्तं निबोधतः। याज्ञवल्क्यस्मृतौ वेदस्मृतिः सदाचारः स्वस्य च प्रियमात्मनः सम्यक् संकल्पजः कामः धर्ममूलम् इदं स्मृतम् इति उक्तम्। सूत्रकारः गौतमः वेदो धर्ममूलं तद्विदांश्च स्मृतिशीले इति कथयति। पूर्वमीमांसाकारेण जैमिनिना उक्तं यत् चोदनालक्षणो अर्थः धर्मः। धर्मसम्बन्धे प्रमुखसिद्धान्तः। धर्मसम्बन्धे बहवः सिद्धान्ताः वर्तन्ते। धर्मशास्त्रकारैः निर्दिष्टः वर्णधर्मः, आश्रमधर्मः, कुलधर्मः, जातिधर्मः, राजधर्मः इत्यादयः प्रतिपादिताः। परञ्च एतेषां श्रुतिप्रतिपादितो धर्मः मूलरूपेण विराजते।
श्रुति प्रतिपादितः धर्मः श्रौतधर्मो भवति। श्रौतधर्मः अस्मिन् भारतवर्षे बहु प्राचीनकालात् आरभ्य अद्यावधिः धर्मम् आश्रित्य कार्यं प्रचलति। प्राचीनशास्त्रकारैः स्वप्रणीतधर्मशास्त्रे धर्मस्य विषये बहुवी चर्चा कृता। साधारणतः धर्मः द्विधः भवति, श्रौतधर्मः स्मार्तधर्मश्चेति। वैदिकानां यागादीनाम् अनुष्ठानविधयः प्रकारभेदाश्च यत्र वर्णिताः सन्ति तत् श्रौतधर्म इति उच्यते। ऋग्वेदसम्बन्धी द्विविधमपि श्रौतसूत्रं भवति, यथा अश्वलायनश्रौतसूत्रं साङ्ख्यायनश्रौतसूत्रं चेति। शुक्लयजुर्वेदस्य कात्यायनश्रौतसूत्रं, कृष्णयजुर्वेदस्य बौधायनश्रौतसूत्रम्, आपस्तम्भश्रौतसूत्रं, हिरण्यकेशिश्रौतसूत्रं चेति विद्यन्ते। भरद्वाजश्रौतसूत्रं, काठकश्रौतसूत्रं, लाट्यायनश्रौतसूत्रं, द्राह्यायनश्रौतसूत्रं, जैमिनीयश्रौतसूत्रम् इत्यादीनि अपि प्रसिद्धानि श्रौतसूत्राणि वर्तन्ते। अथर्ववेदस्य वैतानश्रौतसूत्रं च प्रसिद्धं भवति। एतेषां श्रौतसूत्राणां विभिन्नेषु यागयज्ञादिषु अनुष्ठानेषु प्रयोगो भवति। अतः अनुष्ठानानि तानि यागयज्ञादयश्च श्रौतधर्मः इति उच्यते। स्मार्तधर्मः स्मृतौ ये धर्माः प्रतिपादिताः सन्ति ते भवन्ति स्मार्तधर्मः। श्रुति प्रतिपादितो धर्मः स्मार्तधर्म इति। श्रुतिर्नाम वेदः, श्रुतिस्तु वेदविज्ञेयो धर्मशास्त्रं तु वै स्मृतिः इति मनुः कथयति। विज्ञानेश्वरमते षट् स्मार्तधर्मा वर्तन्ते। ते भवन्ति वर्णधर्मः, आश्रमधर्मः, वर्णाश्रमधर्मः, गुणधर्मः, निमित्तधर्मः, साधारणधर्मश्चेति। तत्र बहवः सन्ति स्मार्तधर्मप्रवक्तारः। पूर्वोक्तानुसारम् अस्माभिः ज्ञातं यत् स्मृतिप्रतिपादितः धर्मः स्मार्तधर्मः इति। तर्हि अत्र स्मार्तधर्मस्यास्य के सन्ति प्रवक्तारः, तेषां विषये विचारः क्रियते। विभिन्नेषु ग्रन्थेषु प्राचीनभारतीयस्मृतिपरम्परासु नैकेषां स्मृतिकर्तॄणां नामानि दृश्यन्ते। तेषु केषाञ्चन स्मृतिकर्तॄणां परिचयः अत्र उपस्थाप्यते। मनुः स्मृतिकारेषु मनुः प्राथम्यं वर्तते। मनुस्मृतिः स्मृतिसाहित्यस्य चरमपराकाष्ठा भवति। वर्णाश्रमधर्मप्रतिपादकतया अस्माकं भारतीयानां धर्मप्राणानां प्रामाण्ये मनुस्मृतिनामको ग्रन्थः सर्वोत्कृष्टः वर्तते। ग्रन्थेऽस्मिन् वर्णधर्मः, आश्रमधर्मः, वर्णाश्रमधर्मः, गुणधर्मः, निमित्तधर्मः, साधारणधर्मश्चेति स्मार्तधर्मः भगवता मनुना प्रतिपादितः। मनुस्मृतौ द्वादशाध्यायाः सन्ति। 94,600 श्लोकाश्च वर्तन्ते। अस्या भाषा सरला सुगमा च। धर्मशास्त्रेतिहासकारेण मनुः समयः ख्रीष्टपूर्व 200 आरभ्य 100 मध्ये भवेदिति प्रतिपादितं। याज्ञवल्क्यः स्मृतिकारेषु याज्ञवल्क्यः यथा सुव्यवस्थितस्तथैव याज्ञवल्क्यस्मृतिरपि सुव्यवस्थिता वर्तते। ग्रन्थोऽयं यथा धर्मशास्त्रविषयगुम्फितः तथैव सामाजिकदृष्टिकोणानुसारेण समादृतो अस्ति। अस्यां स्मृतौ आचारव्यवहारप्रायश्चित्तभेदेन त्रयोऽध्यायाः सन्ति। समेषां विषयाणां साङ्गोपाङ्गविवेचनमत्र योगीश्वरेण 12,100 श्लोकैः विहितं। शुक्लयजुर्वेदीयोऽयम् इति प्रसिद्धिः। बृहदारण्यक उपनिषदि याज्ञवल्क्यस्य आख्यायिका प्राप्यते। काणे महाभागेन याज्ञवल्क्यस्य समयः ख्रीष्टपूर्व 300 आरभ्य 100 मध्ये भवेदिति लिखितं। गौतमस्य स्थानं धर्मसूत्रकारेषु महत्त्वपूर्णम् अस्ति। याज्ञवल्क्येन मनुस्मृतौ धर्मशास्त्रकारत्वेन गौतमस्य नाम उद्धृतं। तद् यथा मन्वत्री विष्णुहारित याज्ञवल्क्योऽसनङ्गिरा यमापस्तम्भसंवर्ता कात्यायन बृहस्पति पराशर व्यासशङ्ख लिखिता दक्ष गौतमौ साता तपो वसिष्ठश्च धर्मशास्त्रप्रयोजकः इति। अयं सर्वप्राचीनधर्मसूत्रकारो भवति।
ऐतिहासिकानां धर्मशास्त्रमर्मज्ञानां च इदम् एव मतं भवति। अनेन प्रणीतः ग्रन्थः गौतमधर्मसूत्रम्। ग्रन्थेऽस्मिन् सम्भूय 28 अध्यायाः सन्ति। कलकत्ता संस्करणे एकः अतिरिक्तः कर्मविपाक नामको अध्यायः वर्तते। काणे महोदयाना अनुसारं ख्रीष्टपूर्व 600तः आरभ्य 400 मध्ये गौतमधर्मसूत्रस्य रचना जाता इति। ततः परं पराशरविषये चर्चा क्रियते। पराशरः स्मृतिकारेषु अन्यतमः। योगीश्वर याज्ञवल्क्येन पराशरः स्मृतिकारत्वेन गृहीतः। कलौ युगे स्मृतेरस्या प्राधान्यं वर्तते। अस्यां प्रथमाध्याये धर्माचारादीनां वर्णनं, द्वितीयाध्याये गृहस्थधर्मविचारः, तृतीयाध्याये अशौचव्यवस्था, चतुर्थाध्याये विविधप्रायश्चित्तं, पंचमे अध्याये प्रायश्चित् ब्राह्मणमहत्ववर्णनं, अष्टमे अध्याये धर्माचरणनिन्द्य ब्राह्मणयोर्विचारः गोरक्षणविचारः, नवमाध्याये गोसेवा गोवध प्रायश्चित्तविचारः, दशमाध्याये अगम्यागमन प्रायश्चित्तम्, एकादशे अभक्ष्यभक्षण प्रायश्चित्तं, द्वादशाध्याये सामान्य प्रायश्चित्तविचाराश्च विचार्यन्ते। वस्तुतः पराशर स्मृतेः महत्त्वं कलौ युगे वर्तते। उच्यते कृते तु मानवः स्मृति त्रेतायां गौतमः स्मृतः, द्वापरे शङ्खलिखितौ कलौ पाराशरी अवचः इति। काणे महोदयानां मतानुसारम् एतेषां कालः प्रथमशताब्दीतः पञ्चमशताब्दी एव भवति। विष्णुः धर्मसूत्रकारेषु विष्णुः सुप्रख्यातः। विष्णुप्रणीतं विष्णुधर्मसूत्रं प्रसिद्धं वर्तते। धर्मसूत्रमिदं यजुर्वेदशाखया सह सम्बन्धं। वस्तुतः विष्णुधर्मसूत्रविषये एतावत् पर्यन्तं तादृशं किमपि सुदृढं प्रमाणं नोपलभ्यते। 11 संख्यकेषु भागेषु वर्णितम् इदं धर्मसूत्रं गौतमधर्मसूत्रवत् प्राचीनं न भवति। अतीव सरलशैल्यां व्याकरणनियमानुकूल्येन चात्र सूत्राणि विष्णुना लिखितानि। ग्रन्थेऽस्मिन् 100 परिमिताः अध्यायाः सन्ति। प्रथमद्वितीयाध्याययोः पूर्णरूपेण श्लोकाः निबद्धाः सन्ति, किन्तु अवशिष्टाः अध्यायाः गद्यपद्योभयात्मिकाः भवन्ति। धर्मसूत्रे अस्मिन् अध्यायेषु इन्द्रवज्रा उपजाति त्रिष्टुप्छन्दसां प्रयोगः दृश्यते। अस्य समयः ख्रीष्टपूर्व 300 आरभ्य 100 मध्ये भवितुम् अर्हति इति काणे महाभागानाम् अभिमतम्। ततः परम् आगच्छति सूत्रकारः आपस्तम्भः। धर्मसूत्रकारेषु आपस्तम्भो अन्यतमः। आपस्तम्भनाम्ना श्रौत गृह्य धर्मसूत्राणि उपलभ्यन्ते। भाषादृष्ट्या रचनादृष्ट्या च आपस्तम्भीय गृह्य सूत्रं धर्मसूत्रं चेति एकेनैव आचार्येण विरचितमिति प्रतिभाति। धर्मसूत्रेऽस्मिन् 2 प्रश्नौ, प्रत्येकस्मिन् प्रश्ने चैकादशपटलाः सन्ति। आपस्तम्भस्य जन्मस्थानविषये बहुमतभेदो दृश्यते। केषाञ्चन मते उत्तरभारतस्य पञ्जाबप्रदेशे आपस्तम्भस्य जन्म अभूत् इति। धर्मसूत्रकारस्यास्य आपस्तम्भस्य नामोल्लेखः याज्ञवल्क्येन स्वस्मृतौ विहितः। अस्य रचना ख्रीष्टपूर्व 600तः आरभ्य 300 मध्ये जातेति काणे महाभागानां मतं। बौधायनः आचार्य बौधायनः कृष्ण यजुर्वेद शाखाध्यायी आसीदिति विज्ञायते। अयमेकः सुप्रसिद्धः धर्मसूत्रकारः। बौधायन धर्मसूत्रं गौतम धर्मसूत्रात् अर्वाचीनम्, आपस्तम्भ धर्मसूत्राच्च प्राचीनं भवति। धर्मसूत्रमिदं यजुर्वेदेन सह सम्बन्धं। धर्मसूत्रस्यास्य विभाजनं 4 प्रश्नेषु कृत्वा बर्नीलमहोदयेन प्रकाशनं कृतं। प्रश्नचतुष्टयात्मके अस्मिन् धर्मसूत्रे 4th प्रश्नः क्षेपकः प्रतिभाति। बौधायनस्य देशविषये समालोचकेषु मतैक्यं नास्ति। केषाञ्चन मते बौधायनो दाक्षिणात्यः, यतो हि सम्प्रति बौधायनीयाः दक्षिणभारते एव प्राप्यन्ते। वेदभाष्यकारः सायणाचार्योऽपि बौधायनीय एव। अतः एतस्मात् ज्ञायते यत् बौधायनो दाक्षिणात्य इति। परन्तु मतमिदं खण्डितं काणे महाभागेन। सप्रमाणं तेन उल्लिखितं यत् बौधायनेन दाक्षिणात्यानां परिगणना नीचजातिषु कृता, न कोऽपि स्वजातिम् अधः पातयति। अतएव बौधायनः
कदापि न दाक्षिणात्यो भवितुम् अर्हतीति। बौधायनस्य कालः 500कात् आरभ्य 200 ख्रीष्टपूर्वमध्ये भवितुम् अर्हतीति काणे महोदयानाम् अभिमतम्। कुल्लुकभट्टः सुप्रसिद्धस्मृतिग्रन्थस्य मनुस्मृतेः भाष्यकारत्वेन विद्वच्छेखरस्य कुल्लुकभट्टस्य ख्यातिः सर्वजनविदितो अस्ति। कुल्लुकमहोदयः गौडदेशस्य नन्दनग्रामनिवासी आसीत्। अस्य पितुर्नाम दिवाकरभट्टो भवति। एतत्कृतटीकायाः मङ्गलश्लोकादेव ज्ञायते यत् काश्यामेव स्थित्वा विदुषां हिताय कुल्लुकेन मन्वर्थमुक्तावली विरचिता। अस्य पिता सुयोग्यविद्वान् आसीत्। कुल्लुकेन श्राद्धसागरे लिखितं यत् स्वपितृचरणानाम् आदेशेनैव खण्डत्रयेण स्मृतिसागरः विरचितः। अयं मीमांसा न्याय वेदान्त व्याकरणादिशास्त्रेषु अपि पारदर्शिताम् अर्जितवान्। अस्य विद्वत्तायाः सम्पूर्णः परिप्रकाशः मन्वर्थमुक्तावल्याम् एव जातः। वर्धमान रघुनन्दनौ कुल्लुकस्य चर्चा स्वग्रन्थे कुरुतः। अतः 300+ ख्रीष्टसंवत्सरात् पूर्वमपि तत्कृतटीकायाः लोकप्रियता आसीत् इति ज्ञायते। उपर्युक्त विवेचनानुसारं कथयितुं शक्यते यत् 13शतकस्य उत्तरार्धः 14शतकस्य पूर्वार्धः वा कुल्लुकस्य रचनाकालो भवितुम् अर्हति इति। ततः परं मेधातिथिविषये चर्चां करिष्यते। भाष्यकारेषु मेधातिथेः स्थानम् अन्यतमम् अस्ति। मनुस्मृतेः बहुषु भाष्येषु अपि मेधातिथिकृतं भाष्यं प्रथमं प्रधानं च। बुहलर्मतानुसारं ज्ञायते यदयं मेधातिथिः कश्मीरवास्तव्य इति। मेधातिथिकृतमनुस्मृतिभाष्यस्य नाम मनुभाष्यं। मेधातिथेः अपरा एका कृतिरस्ति यस्याः नाम भवति स्मृतिविवेकः। अस्मादेव अनेन उद्धरणानि संगृह्य मनुस्मृतिव्याख्यायां लिखितानि। मेधातिथेः समयः 20-800 ख्रीष्टाब्दात् 1000 ख्रीष्टाब्दमध्ये एव भवितुम् अर्हति इति काणे महोदयानाम् अभिमतम्। विज्ञानेश्वरः धर्मशास्त्रभाष्यसाहित्याकाशे श्रीपरमहंसपरिव्राजकविज्ञानेश्वरभट्टारकस्य महद्वैशिष्ट्यं वरिवर्तत इति। अनेन याज्ञवल्क्यस्मृतेरुपरि मिताक्षरा नाम्नी टीका कृता। मिताक्षरायाम् एव विज्ञानेश्वरस्य विद्वत्प्रतिभा प्रदर्शिता अस्ति। विज्ञानेश्वरेण मिताक्षरायां 2000 वर्षात् प्राक् प्रचलितानां मतानां सारतत्त्वं गृहीतं। विज्ञानेश्वरस्य भाष्यान्ते आत्मनः नाम विज्ञानयोगीति लिखितं। तत्त्वविज्ञाननाथस्य विज्ञानेश्वरस्य मिताक्षरायाः व्यवहाराध्याये बहूनां व्यवहाराणां चर्चा दृश्यते। तत्र च दायभागस्य प्रमुखं वैशिष्ट्यं दृश्यते। विज्ञानेश्वरोऽयं श्रीभारद्वाजपद्मनाभभट्टोपाध्यायस्य सुपुत्रः आसीत्। अयं परमहंसस्य उत्तमः शिष्यः। अयं दाक्षिणात्यः। डॉक्टर काणे महोदयस्य मतानुसारं मिताक्षरायाः समयः 70-100 ख्रीष्टसंवत्सरात् आरभ्य 100-100 ख्रीष्टसंवत्सर मध्यभागे भवितुम् अर्हति। लक्ष्मीधरः धर्मशास्त्रे निबन्धसाहित्याकाशे प्रप्रथमः सर्वप्राचीनतमश्च निबन्धकारोऽयं लक्ष्मीधरः। अस्य पिता श्री हृदयधरभट्टः राठौरो राज्यां प्रधानमन्त्रिपदे नियुक्तः आसीत्। गोविन्दचन्द्रस्य शान्तिप्रियशासनं विजयाभियानं च मन्त्री लक्ष्मीधरेणैव सम्पादितम् आसीत् इति तत्प्रणीतकृत्यकल्पतरौ राजधर्मप्रकरणादेव ज्ञायते। अयं मिथिलावास्तव्यः। यतो हि प्रणीतस्यास्य ग्रन्थस्य प्रचारः प्रसारश्च मिथिलायां सर्वाधिकतया जातः। आचार व्यवहार राजधर्म तीर्थादिविषयेषु निबन्धग्रन्थे अस्मिन् चर्चा दृश्यते। लक्ष्मीधरोऽयं गोविन्दचन्द्रस्य राजमन्त्री आसीत्। तस्मात् 12 शतकम् अस्य समय इति काणे महोदयानाम् अभिमतम्। हेमाद्रिः दक्षिणभारतीयस्मृतिनिबन्धकारेषु हेमाद्रेः स्थानम् अन्यतमम् अस्ति। हेमाद्रि प्रणीत चतुर्वर्गचिन्तामणिः प्राचीनधार्मिककृत्यानां विश्वकोशो भवति। चतुर्वर्गचिन्तामणेः प्रसिद्धिः हेमाद्रि नाम्ना वर्तते।
अस्य हेमाद्रेः पितुर्नाम कामदेवः पितृव्यस्य नाम वासुदेवश्चासीत्। वत्सगोत्रोत्पन्नः हेमाद्रिः देवगिर्यां यादवराज्यः महादेवस्य राजमन्त्री आसीत्। महादेवस्य उत्तराधिकारिणः रामचन्द्रस्यापि मन्त्रित्वेन हेमाद्रिः आसीत्। अस्मात् स्पष्टं भवति यत् त्रयोदशशतकस्य उत्तरार्धे हेमाद्रिः जीवितः आसीत् इति। चतुर्वर्गचिन्तामणिं विहाय हेमाद्रेरपि अन्ये ग्रन्थाः सन्ति। ते यथा श्राद्धकल्पः, मुक्ताफलस्य, बोधदेवकृतस्य कैवल्यदीपभाष्यं, वाग्भट्टकृताष्टाङ्गहृदयोपरि आयुर्वेदरसायनी नाम्नी टीका, शौनकप्रणवकल्पस्य भाष्यं चेति हेमाद्रेः शास्त्रनैपुण्यम् एते ग्रन्थाः प्रदर्शयन्ति। ततः परं नीलकण्ठः धर्मशास्त्रसाहित्याकाशे सुप्रसिद्धधर्मनिबन्धृत्वेन भट्टनीलकण्ठस्य अद्वितीयं स्थानं वर्तते। अस्य पितुर्नाम शङ्करभट्टः, मातुर्नाम च गङ्गादेवी। नारायणभट्टस्य रामकृष्णभट्टः, शङ्करभट्टश्च द्वौ पुत्रौ आस्ताम्। शङ्करभट्टस्य द्वौ पुत्रौ नीलकण्ठः, दामोदरश्चेति। तयोर्कनिष्ठः नीलकण्ठभट्टः। नीलकण्ठभट्टेन विरचितः ग्रन्थः भगवन्तभास्करः, व्यवहारतत्त्वं, दत्तकनिर्णयः, धर्मप्रकाशः, श्राद्धप्रकाशश्चेति। नीलकण्ठस्य रचनाकालः दशोत्तर-षट्शतोत्तर-एकसहस्रतमात् आरभ्य पञ्चचत्वारिंशदधिक-षट्शतोत्तर-एकसहस्रतम ख्रीष्टाब्दमध्ये भवेदिति डॉक्टर काणे महाभागानाम् अभिमतम्। स्मार्तधर्मस्य विभागः। विज्ञानेश्वरमतानुसारं स्मार्तधर्मो षड्विधः भवति। तन्मतानुसारं वर्णधर्मः, आश्रमधर्मः, वर्णाश्रमधर्मः, गुणधर्मः, निमित्तधर्मः, साधारणधर्मश्चेति स्मार्तधर्मः षड्विधः। भविष्यपुराणे स्मार्तधर्मः पञ्चधा विभक्तः। ते यथा वर्णधर्मः, आश्रमधर्मः, वर्णाश्रमधर्मः, गुणधर्मः, नैमित्तिकधर्मश्चेति। अत्र उच्यते भविष्यपुराणे वर्णधर्मः स्मृतस्त्वेकः आश्रमाणां मतः परं वर्णाश्रमस्तृतीयस्तु गौणो नैमित्तिकस्तथा इति। यद्वास्तु साधारणधर्मस्यापि वर्णनं भारतीयधर्मपरम्परायां वर्तते। एते साधारणधर्माः वस्तुतः भारतीयधार्मिकपरम्परां प्रथयन्ति इति वैशिष्ट्यम् एतेषां। समेषाम् एतेषां स्मार्तधर्माणां वर्णनं क्रमशः संक्षेपेण क्रियते। वर्णधर्मः। चत्वारः वर्णाः सन्ति। ब्राह्मणाः, क्षत्रियाः, वैश्याः, शूद्राश्चेति चत्वारः वर्णाः सन्ति। ब्राह्मणः, क्षत्रियः, वैश्यः, शूद्रश्च। तेषां कृते ये धर्माः निर्धारिताः ते वर्णधर्माः इति उच्यन्ते। यथोक्तं मनुना अध्यापनम्, अध्ययनं, यजनं, याजनं तथा दानं प्रतिग्रहश्चैव ब्राह्मणानाम् अकल्पयत्। ब्राह्मणस्य अध्यापनम्, अध्ययनं, यजनं, याजनं, दानं, प्रतिग्रहश्चेति षट्धर्माः भवन्ति। क्षत्रियस्य कृते प्रजापालनं मुख्यो धर्मः। अभिषेकादिगुणयुक्तस्य राज्ञः प्रजापरिपालनं परमो धर्मः। तेन सहापि अध्ययनं, यजनं, दानम् इति कर्माणि अपि कल्पितानि सन्ति। परन्तु यजनाध्यापनप्रतिग्रहेषु नास्ति तस्याधिकारः। यथोक्तं मनुना प्रजानां रक्षणं, दानं, यज्ञाध्ययनम् एव च विषयेषु अप्रसक्तिश्च क्षत्रियस्य समासतः इति। वैश्यस्य कृते कृषि, वाणिज्य, पशुपालनादिकं धर्मः। अयमपि अध्ययनदानयजनानि कर्तुं प्रभवति। परन्तु यजनाध्यापनप्रतिग्रहेषु तस्य नास्ति अधिकारः। यथाह मनु। पशूनां रक्षणं, दानं, यज्ञाध्ययनम् एव च वणिक्पथं, कुशीदं च वैश्यस्य कृषिमेव च इति। शूद्रस्य ब्राह्मणक्षत्रियवैश्यानां सेवा परमो धर्मः। एतेषां चतुर्णां वर्णानां कृते धर्मशास्त्रे अनेके नियमाः सन्ति। यथा अध्ययन, यजन, दानेषु त्रिषु कर्मसु द्विजातीनाम् अधिकारः। परन्तु एतेषां जीविकार्थम्
अध्यापनं याजनं प्रतिग्रहश्च ब्राह्मणस्य विशेषधर्मत्वेन परिकल्पितः। क्षत्रियस्य युद्धार्जितेन धनेन जीविकानिर्वाहः कल्पितः। कृषिः पशुपालनादिकं वैश्यस्य विशेषधर्मत्वेन परिकल्प्यते। एतेषां त्रयाणां वर्णानां सेवा शूद्रस्य परमधर्मत्वेन परिकल्प्यते। यथाहो मनु एकमेव तु शूद्रस्य प्रभुकर्म समादिशत् एतेषाम् एव वर्णानां शुश्रूषां मनसूयया च। ततः परम् आश्रमधर्मः। भारतीय धार्मिक परंपरायां चत्वारः आश्रमाः विहिताः वर्तन्ते। ते यथा ब्रह्मचर्याश्रमः, गृहस्थाश्रमः, वानप्रस्थाश्रमः, सन्यासाश्रमश्चेति। अतः शतायुर्वै पुरुषः इति श्रुतिप्रमाणात् मनुष्यः तस्य समग्रस्य आयुषः प्रथमभागे 25 वर्षाणि वेदस्य अध्ययनं कृत्वा ब्रह्मचर्याश्रमे तिष्ठेत्। ततः परम् उत्तमलक्षणयुक्तां कन्यां परिणीय गृहस्थो भूत्वा पुत्रपौत्रादिकम् उत्पाद्य 50 वर्षाणि यावत् तत्र तिष्ठेत्। तदनन्तरं वानप्रस्थः भवेत्। तथा चोक्तं याज्ञवल्क्येन सुतविन्यस्तपत्नीकस्तया वानुगतो वनं वानप्रस्थो ब्रह्मचारी साग्निः सोपासनो व्रजेत् इति। अर्थात पत्नीं त्यक्त्वा वनं प्रति गच्छेत्। यदि पत्नी तेन सह गन्तुम् इच्छति तर्हि तां गृहीत्वा वनं प्रति गच्छेत्। तत्रापि वैतानिके अग्नौ हवनादिकं कृत्वा ब्रह्मचर्यधारणं च कृत्वा वानप्रस्थो भूत्वा तिष्ठेत्। ततः मनुष्यः आयुषः शेषभागे भवेत्। आश्रमादाश्रमं प्रति गत्वा यानि कर्माणि विहितानि तानि सर्वाणि नियमपूर्वकं कुर्यात्। आश्रमचतुष्टये गृहस्थाश्रमस्य श्रेष्ठत्वं सर्वैः स्वीकृतं। गृहस्थाश्रमस्य श्रेष्ठत्वविषये मनुनोक्तं यथा नदी नदाः सर्वे सागरे यान्ति संस्थितिं तथैवाश्रमिणः सर्वे गृहस्थे यान्ति संस्थितिम्। अपरञ्च यथा वायुं समाश्रित्य वर्तन्ते सर्वे जन्तवः तथा गृहस्थमाश्रित्य वर्तन्ते सर्वाश्रमः। एवमेव प्रकारेण गृहस्थाश्रमस्य श्रेष्ठत्वं प्रतिपादितं। ततः परं वर्णाश्रमधर्मः। वर्णविशेषेण सह आश्रमविशेषस्य यः सम्बन्धः तेन च यो धर्मो अनुष्ठीयते स वर्णाश्रमधर्मः। यथा भगवता मनुना उच्यते ब्राह्मणो वैल्यो पौलाशौ क्षत्रियो वाटखादिरौ पैलवौदुम्बरौ वैश्यो दण्डान् अर्हन्ति धर्मतः इति। अर्थात धर्मानुसारेण ब्राह्मण उपनयन समये बिल्ववृक्षस्य अथवा पलाशवृक्षस्य, क्षत्रियः वटवृक्षस्य अथवा खादिरवृक्षस्य, वैश्यः पीलुवृक्षस्य अथवा उदुम्बरवृक्षस्य दण्डं धारयेत्। इयं दण्डव्यवस्था उपनयन समये विधिपूर्वकं पाल्यते। अनेन प्रकारेण वर्णविशेषस्य आश्रमविशेषेण सह यः सम्बन्धः स एव वर्णाश्रमधर्मः पार्थक्येन दृश्यते। ततः परं गुणधर्मः। गुणः सन्धिविग्रहादयः। तान् आश्रित्य यो धर्मः स गुणधर्मः। यथा शास्त्रीयाभिषेकादिगुणयुक्तस्य राज्यः प्रजापरिपालनं परमो धर्मः तच्च दुष्टनिग्रहम् अन्तरेण न सम्भवति, दुष्टपरिज्ञानञ्च व्यवहारेण सम्भवति। अतः राज्यः व्यवहारदर्शनं गुणधर्मः इति उच्यते। स एव राजधर्मो भवति। गुणः सन्धिविग्रहादय षट् यथा मनुना उक्तं। सन्धिश्च विग्रहश्चैव यानम् आसनम् एव च द्वैधीभावं संश्रयं च षड्गुणां चिन्तयेत् सदा इति। अत्र गुणपदेन अभिषेकादिगुणयुक्तो राजा लक्ष्यते। यतो गुणधर्मो नाम राजधर्म इति। राजा क्षत्रियत्वात् राजधर्मः वर्णधर्मत्वेन व्याख्यातः। सामान्य क्षत्रियापेक्षया राज्ञो भेददर्शनात् पृथक्त्वेन राजधर्मः प्रकल्पितः। राजा प्रातरुत्थाय नित्यकर्माणि समाप्य व्यवहारान् दृष्ट्वा मंत्री पुरोहितादिभिरालोच्य चारेभ्यो वार्तां संगृह्य यथास्थानं दूतान् संप्रेष्य अंतःपुरे राजमहिषिभिश्च संभोज्य पुनः रहसि
मन्त्रिभिः सह मन्त्रयित्वा गजस्वादिबलानि परीक्ष्य यथाकालं स्वपेत्। एतेषु व्यवहारदर्शनं मुख्यतमं। तच्च कर्तुं स्वयं असमर्थश्चेत् अन्येन अमात्यादीना तत्कर्म कारयेत्। सव्यवहारः पादचतुष्टयात्मको भवति। प्रथमः भाषापादः, द्वितीयः उत्तरपादः, तृतीयः क्रियापादः, चतुर्थः साध्यसिद्धिपादश्चेति। चतुर्भिः पादैर्व्यवहारस्य निर्णयः क्रियते। तस्यैव व्यवहारस्य यद्यपि अनेकानि पदानि सन्ति तथापि मुख्यत्वेन 18 पदानि मनुना उपदिष्टानि। तानि यथा तेषां माद्यं ऋणादानं, निक्षेपो स्वामी विक्रयः, सम्भूय च समुत्थानं, दत्तस्य अनपाकर्म च, वेतनस्यैव चादानं, संविदश्च व्यतिक्रमः, क्रय विक्रयानुशयो, विवादः स्वामिपालयोः। सीमा विवादो धर्मश्च पारुष्ये दण्डवाचिके, स्तेयञ्च साहसं चैव स्त्रीसंग्रहणम् एव च, स्त्रीपुंधर्मो विभागश्च द्यूतम् आह्वय एव च, पदान्यष्टादशैतानि व्यवहारस्थिताविह इति। राज्ञः व्यवहारदर्शनं सम्यक् रूपेण कर्तव्यम् इति राजधर्मः। एवमेव प्रकारेण शास्त्रे गुणधर्मो अपि वर्णितो वर्तते। निमित्तधर्मः, निमित्तं नाम पापं, तदधिकृत्य क्रियमाणो धर्मः निमित्तधर्मः, अर्थात् प्रायश्चित्तानुष्ठानं। निमित्तधर्मो भवति प्रायश्चित्तधर्मः। विहितस्य अकरणे निन्दितस्य च पालने प्रायश्चित्तादिकं क्रियते। निमित्तधर्मः तदेव उच्यते। पापं निमित्तीकृत्य प्रायश्चित्ताचरणं, विहितस्य अनुष्ठानात् अविहितस्य अनुष्ठानात् निन्दितस्य च सेवनात् प्रायश्चित्ताचरणम् अपि निमित्तधर्मः भवति। उक्तं भगवता याज्ञवल्क्येन यत् विहितस्य अनुष्ठानात् निन्दितस्य च सेवनात् अनिग्रहाच्चेन्द्रियाणां नरः पत्तनं रुच्छति इति। अपि च अन्यानि अपि निमित्तानि धर्माणि सन्ति। पुत्रे जाते वैश्वानरं द्वादशकपालं निर्वपेत्, जातकर्मादिकम् अपि निमित्तधर्मपदेनापि तत्र उच्यते। अपि च ग्रहणस्नानादिकम् अपि निमित्तधर्मपदेन अपि शास्त्रेषु उच्यन्ते। स एव निमित्तधर्मः वस्तुतः मानवं स्वधर्मपालनाय प्रवर्तयति। साधारणधर्मः आचाण्डालात् ब्राह्मणानां सर्वेषां कृते यो धर्मः श्रुतिस्मृतिभिः विहितो अस्ति, स एव धर्मः साधारणधर्मपदेन उच्यते। यथा अहिंसा परमो धर्मः, मा हिंस्यात् सर्वभूतानि इत्यादयः। यथोक्तं मनुना अहिंसा सत्यमस्तेयं शौचम् इन्द्रियनिग्रहः, एतं सामासिकं धर्म चातुर्वर्ण्य अब्रवीन् मनु इति। पुनश्च याज्ञवल्क्येन अपि उच्यते अहिंसा सत्यमस्तेयं शौचम् इन्द्रियनिग्रहः, दानं दमो दया क्षान्ति सर्वेषां धर्मसाधनम्। अपि च भगवता मनुना दशकं धर्मलक्षणं यदुक्तमस्ति, धृति क्षमा दमो स्तेयं शौचम् इन्द्रियनिग्रहः धीर्विद्या सत्यमक्रोध दशकं धर्मलक्षणम् इत्यत्र विद्यां परित्यज्य अन्ये नवधर्माः साधारणधर्मपदेन उच्यन्ते। भारतदेशं धर्मनिरपेक्षं राष्ट्रं भवति। अस्मिन् देशे कस्यापि मतस्य प्राधान्यं प्राशस्त्यं प्रामुख्यं नैव वर्तते। समस्तानां मतावलम्बिनां कृते अयं देशः स्वदेशपदेन उच्यते, जन्मभूमिः पदेन उच्यते। स्वदेश इति उक्ते राष्ट्रं भवति। राष्ट्रं नाम यत्र बहुभाषावलम्बिनः बहुमतावलम्बिनः विराजन्ते तिष्ठन्ति। वस्तुतः अयं देशः बहुभाषावलम्बिनां बहुमतावलम्बिनां यतो हि वर्तते, तस्मात् अत्र धर्मोऽपि बहुविधः भवति। अतः देशोऽयं धर्मनिरपेक्षः इति उच्यते। अस्मिन् देशे धर्ममाध्यमेन धर्मद्वारा प्रायशः समग्राणि कार्याणि सम्पाद्यन्ते। सर्वे धर्मावलम्बिनः भवन्ति। एवञ्च अन्यस्य धर्मस्य विरोधं नैव कुर्वन्ति। स्वस्य धर्मस्य पालनं प्रसारं प्रचारञ्च कुर्वन्ति। अन्यं धर्मं प्रति एते सहनशीलाः भवन्ति।
अतः अस्य देशस्य महत्वपूर्णं वैशिष्ट्यं भवति यद् अयं देशः धार्मिकः देशः अपि धर्मनिरपेक्षे सति अयं देशः धर्मप्रधानोऽपि देशः भवति। अत्र लोकः धर्मप्रधानाः भवन्ति। अतः अस्मिन् देशे धर्मशास्त्राणि विरचितानि सन्ति। वस्तुतः अयं धर्मः अत्र द्विविधः भवति, श्रौतधर्मः स्मार्तधर्मश्चेति। श्रुतिप्रतिपादितः धर्मः श्रौतधर्मः, स्मृतिप्रतिपादितश्च धर्मः स्मार्तधर्मः भवति। तत्र श्रुतिप्रतिपादितः धर्मः यागयज्ञादयः भवन्ति। स्मृतिप्रतिपादिताश्च धर्मः स्मृतौ धर्मशास्त्रे प्रतिपादितः ये आचारव्यवहारप्रायश्चित्तसंस्काररूपाः धर्माः त एव उच्यन्ते। तत्र स्मार्तधर्माः षड्विधाः भवन्ति: वर्णधर्मः, आश्रमधर्मः, वर्णाश्रमधर्मः, गुणधर्मः, निमित्तधर्मः, साधारणधर्मश्चेति। एते सर्वे विषयाः अत्र अस्माभिः पाठे अस्मिन् पठिताः। अपि च अस्य स्मार्तधर्मस्य ये प्रवक्तारः भवन्ति ते वस्तुतः चतुर्भिः विभज्यन्ते। यथा तत्र सूत्रकाराः, स्मृतिकाराः, भाष्यकाराः, निबन्धकाराश्चेति। मनु, याज्ञवल्क्य, पराशर, विष्णुआदयः स्मृतिकाराः भवन्ति। गौतम, आपस्तम्बादयः तत्र सूत्रकाराः भवन्ति। विज्ञानेश्वर, कुल्लुकादयः तत्र भाष्यकाराः भवन्ति। हेमाद्रि, लक्ष्मीधर प्रभृतयः तत्र निबन्धकाराः भवन्ति। समेषां धर्मशास्त्रकाराणां स्मार्तधर्मप्रवक्तॄणां विषये अस्माभिः सदेशकालकृतिपूर्वकम् आलोचनं कृतम्।